श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामात् अधिवसञ्जीयात् कश्चित् अद्भुतकेसरी। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामाददिवसञ्जीयात् कश्चित् अद्भुतकेसरी। तपनेन्द्वग्निनयनः तापान् अपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः। आकण्ठम् आदिपुरुषं कण्ठीरवम् उपरि कुण्ठितारातिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिम् उपासे। बन्धुम् अखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयम् विषमविलोचनमीडे वेगवती पुलिनकेळिनरसिंहम्। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यन्मुखावस्थितिः। प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेषजगतां कामासिका केसरी। विकस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गळविनिर्गळद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम्। अहं प्रथमिकामितः प्रकटिता हवाबाहवः सटापटलभीषणे सरभसाटहासोद्भटे स्फुरत्कृदि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिविषज्यते व्यज्यते। त्वयि रक्षति रक्षकैकिमन्यैः त्वयि चारक्षति रक्षकैकिमन्यैः इति निश्चिदधीश्रयामि नित्यम्। नृहरे वेगवती तटाश्रयं त्वाम् त्वयि रक्षति रक्षकैकिमन्यैः त्वयि चारक्षति रक्षकैकिमन्यैः इति निश्चिदधीश्रयामि नित्यम्। नृहरे वेगवती तटाश्रयं त्वाम्। इत्थं स्तुतः सकृदिहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्। इत्थं स्तुतः सकृदिहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।